satatyai yo namaha ya devi sarva bhuteshu etadrishya vidyate satatyai satatyai namo namaha ya devi sarva bhuteshu bhuteshu satita satatyai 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 yo namaha ya devi sarva bhuteshu Devi Devi Sooktam.
प्रकृता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु पुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां च अखिलेषु या भूतेषु सततं तस्यै धत्रि देव्यै नमो नमः जितिरूपेण या कृष्णम् एतद्व्यत्य स्थिता जगत् नमस्तस्यै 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 नमो नमः